श्रीहनुमते स्तोत्रम्। शृणु देवि प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमति स्तोत्रमुत्तमं। तप्तहाटकसङ्काशं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जी कौपीनकं हेमा मययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं। त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैस्तो राक्षसारिं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वलङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं। सप्तवर्णमयं देवं हरीशं तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम्। अष्टदशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रासाददाहनम्। अतसे पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकम्। द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं। मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम्। त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणः सर्वैः संस्तुतं प्रणमाम्यहम्। हाहाकारमुखान्तनित्यदहना ज्वालासमूहोज्ज्वलं विद्वन्मण्डलजातरोषपरुषं श्रीरामदासं विभुं। सञ्चूर्णीकृतधूम्रलोचनमहा यक्षादिरक्षोबलं तं वन्दे रविधारणं सुरवरैर्वन्द्यं समीरात्मजं। रघुपतिपदभक्तं किङ्किणीकोत्तमाङ्गं मुकुलितकरपद्मं मोदयानं तरङ्गे पुलकितविपुलाङ्गं पुण्यलीलानुषङ्गं वनचरकुलनाथं वायुपुत्रं नतोऽस्मि। शृणु देवि प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमति स्तोत्रमुत्तमं। तप्तहाटकसङ्काशं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जी कौपीनकं हेमा मययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं। त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहम्। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैस्तो राक्षसारिं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वलङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं। सप्तवर्णमयं देवं हरीशं तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम्। अष्टदशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रासाददाहनम्। अतसे पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकम्। द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणम्। मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम्। त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणः सर्वैः संस्तुतं प्रणमाम्यहम्। हाहाकारमुखान्तनित्यदहना ज्वालासमूहोज्ज्वलं विद्वन्मण्डलजातरोषपरुषं श्रीरामदासं विभुं सञ्चूर्णीकृतधूम्रलोचनमहा यक्षादिरक्षोबलं तं वन्दे रविधारणं सुरवरैर्वन्द्यं समीरात्मजं। रघुपतिपदभक्तं किङ्किणीकोत्तमाङ्गं मुकुलितकरपद्मं मोदयानं तरङ्गे पुलकितविपुलाङ्गं पुण्यलीलानुषङ्गं वनचरकुलनाथं वायुपुत्रं नतोऽस्मि। शृणु देवि प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमतिस्तोत्रमुत्तमं। तप्तहाटकसङ्काशं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जे कौपीनकं हेमा मययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं। त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहम्। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैस्तो राक्षसारिं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वलङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं। सप्तवर्णमयं देवं हरीशं तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम्। अष्टदशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रासाददाहनम्। अतसे पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकम्। द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं। मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम्। त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणः सर्वैः संस्तुतं प्रणमाम्यहम्। हाहाकारमुखान्तनित्यदहना ज्वालासमूहोज्ज्वलं विद्वन्मण्डलजातरोषपरुषं श्रीरामदासं विभुं सञ्चूर्णीकृतधूम्रलोचनमहा यक्षादिरक्षोबलं। तं वन्दे रविधारणं सुरवरैर्वन्द्यं समीरात्मजं। रघुपतिपदभक्तं किङ्किणीकोत्तमाङ्गं मुकुलितकरपद्मं मोदयानं तरङ्गे पुलकितविपुलाङ्गं पुण्यलीलानुषङ्गं वनचरकुलनाथं वायुपुत्रं नतोऽस्मि। शृणु देवि प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमतिस्तोत्रमुत्तमं। तप्तहाटकसङ्काशं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जी कौपीनकं हेमा मययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं। त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैस्तो राक्षसारिं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वलङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं। सप्तवर्णमयं देवं हरीशं तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम्। अष्टदशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रासाददाहनम्। अतसे पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं। द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं। मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम्। त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणः सर्वैः संस्तुतं प्रणमाम्यहम्। हाहाकारमुखान्तनित्यदहना ज्वालासमूहोज्ज्वलं विद्वन्मण्डलजातरोषपरुषं श्रीरामदासं विभुं। सञ्चूर्णीकृतधूम्रलोचनमहा यक्षादिरक्षोबलं तं वन्दे रविधारणं सुरवरैर्वन्द्यं समीरात्मजं। रघुपतिपदभक्तं किङ्किणीकोत्तमाङ्गं मुकुलितकरपद्मं मोदयानं तरङ्गे पुलकितविपुलाङ्गं पुण्यलीलानुषङ्गं वनचरकुलनाथं वायुपुत्रं नतोऽस्मि। शृणु देवि प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमतिस्तोत्रमुत्तमं। तप्तहाटकसङ्काशं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जी कौपीनकं हेमा मययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं। त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहम्। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैस्तो राक्षसारिं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वलङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं। सप्तवर्णमयं देवं हरीशं तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम्। अष्टदशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रासाददाहनम्। अतसे पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकम्। द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं। मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम्। त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणः सर्वैः संस्तुतं प्रणमाम्यहम्। हाहाकारमुखान्तनित्यदहना ज्वालासमूहोज्ज्वलं विद्वन्मण्डलजातरोषपरुषं श्रीरामदासं विभुं सञ्चूर्णीकृतधूम्रलोचनमहा यक्षादिरक्षोबलं तं वन्दे रविधारणं सुरवरैर्वन्द्यं समीरात्मजं। रघुपतिपदभक्तं किङ्किणीकोत्तमाङ्गं मुकुलितकरपद्मं मोदयानं तरङ्गे पुलकितविपुलाङ्गं पुण्यलीलानुषङ्गं वनचरकुलनाथं वायुपुत्रं नतोऽस्मि। शृणु देवि प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमतिस्तोत्रमुत्तमं। तप्तहाटकसङ्काशं नानापुष्पविराजितं उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जी कौपीनकं हेमा मययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं। त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तं आञ्जनेयं नमाम्यहम्। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैस्तो राक्षसारिं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वलङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं। सप्तवर्णमयं देवं हरीशं तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम्। अष्टदशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रासाददाहनम्। अतसे पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकम्। द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं। मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम्। त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणः सर्वैः संस्तुतं प्रणमाम्यहम्। हाहाकारमुखान्तनित्यदहना ज्वालासमूहोज्ज्वलं विद्वन्मण्डलजातरोषपरुषं श्रीरामदासं विभुं सञ्चूर्णीकृतधूम्रलोचनमहा यक्षादिरक्षोबलं तं वन्दे रविधारणं सुरवरैर्वन्द्यं समीरात्मजं। रघुपतिपदभक्तं किङ्किणीकोत्तमाङ्गं मुकुलितकरपद्मं मोदयानं तरङ्गे पुलकितविपुलाङ्गं पुण्यलीलानुषङ्गं वनचरकुलनाथं वायुपुत्रं नतोऽस्मि। शृणु देवि प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमतिस्तोत्रमुत्तमं। तप्तहाटकसङ्काशं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जी कौपीनकं हेमा मययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं। त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तं आञ्जनेयं नमाम्यहम्। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैस्तो राक्षसारिं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वलङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं। सप्तवर्णमयं देवं हरीशं तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम्। अष्टदशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रासाददाहनम्। अतसे पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं। द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं। मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम्। त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणः सर्वैः संस्तुतं प्रणमाम्यहम्। हाहाकारमुखान्तनित्यदहना ज्वालासमूहोज्ज्वलं विद्वन्मण्डलजातरोषपरुषं श्रीरामदासं विभुं सञ्चूर्णीकृतधूम्रलोचनमहा यक्षादिरक्षोबलं तं वन्दे रविधारणं सुरवरैर्वन्द्यं समीरात्मजं। रघुपतिपदभक्तं किङ्किणीकोत्तमाङ्गं मुकुलितकरपद्मं मोदयानं तरङ्गे पुलकितविपुलाङ्गं पुण्यलीलानुषङ्गं वनचरकुलनाथं वायुपुत्रं नतोऽस्मि। शृणु देवि प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमतिस्तोत्रमुत्तमं। तप्तहाटकसङ्काशं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जी कौपीनकं हेमा मययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं। त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहम्। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैस्तो राक्षसारिं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वलङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणम्। सप्तवर्णमयं देवं हरीशं तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम्। अष्टदशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रासाददाहनम्। अतसे पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकम्। द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं। मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम्। त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणः सर्वैः संस्तुतं प्रणमाम्यहम्। हाहाकारमुखान्तनित्यदहना ज्वालासमूहोज्ज्वलं विद्वन्मण्डलजातरोषपरुषं श्रीरामदासं विभुं। सञ्चूर्णीकृतधूम्रलोचनमहा यक्षादिरक्षोबलं तं वन्दे रविधारणं सुरवरैर्वन्द्यं समीरात्मजं। रघुपतिपदभक्तं किङ्किणीकोत्तमाङ्गं मुकुलितकरपद्मं मोदयानं तरङ्गे पुलकितविपुलाङ्गं पुण्यलीलानुषङ्गं वनचरकुलनाथं वायुपुत्रं नतोऽस्मि। शृणु देवि प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमतिस्तोत्रमुत्तमं। तप्तहाटकसङ्काशं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनकं हेमा मययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं। त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहम्। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैस्तो राक्षसारिं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वलङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं। सप्तवर्णमयं देवं हरीशं तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम्। अष्टदशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रासाददाहनम्। अतसे पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकम्। द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणम्। मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम्। त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणः सर्वैः संस्तुतं प्रणमाम्यहम्। हाहाकारमुखान्तनित्यदहना ज्वालासमूहोज्ज्वलं विद्वन्मण्डलजातरोषपरुषं श्रीरामदासं विभुं सञ्चूर्णीकृतधूम्रलोचनमहा यक्षादिरक्षोबलं तं वन्दे रविधारणं सुरवरैर्वन्द्यं समीरात्मजं। रघुपतिपदभक्तं किङ्किणीकोत्तमाङ्गं मुकुलितकरपद्मं मोदयानं तरङ्गे पुलकितविपुलाङ्गं पुण्यलीलानुषङ्गं वनचरकुलनाथं वायुपुत्रं नतोऽस्मि। श्रीहनुमतस्तोत्रं श्रीहनुमतार्पणमस्तु। ॐ श्रीहनुमते नमः।